शुभं भवतु इच्छाशक्ति ज्ञानशक्तिपरावरणचिदानन्द पराकार पञ्चारषेण प्रवरान्विता परमासुदेव गोत्रोद्भवस्य गन्धमादन महाराज वर्मणः पौत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु इच्छाशक्ति ज्ञानशक्तिपरावरणचिदानन्द पराकार पञ्चारषेण प्रवरान्विता परमासुदेव गोत्रोद्भवस्य यावत्पर्वत महाराज वर्मणः पुत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु इच्छाशक्ति ज्ञानशक्तिपरावरणचिदानन्द पराकार पञ्चारषेण प्रवरान्विता परमासुदेव गोत्रोद्भवस्य लीलाविवाहार्थम् आचन्द्रार्कम् अनेककोटि शिवभुवनानन्तरम् नित्यादिशोदानन्द सकललोक सुभालाभ्यर्थम् एकविंशतिसङ्ख्यजा उभयकुल उभयमम् पुरुषोत्तरम् महादानम् कन्यादानम् निजमिति पूर्वकम् ममगृहम् प्रतिविवाहार्थम् आगतम् ओङ्कारेश्वर वरमिदम् इमम् मधुभक्तेन पूजयिष्ये नक्षत्रा समस्त भक्तजनानां दशपूर्वेषां दशापदेशां कन्ये कन्ये मे देहिवाश्रयो परमे ओंकारेश्वर शर्मैलां गोष्ठानि राजामूर्ते सावधानात् शुभलग्ने सावधानात् श्रीलक्ष्मीनारायण चिन्तन सावधानात् ब्रह्मावरुदर्मरुत्कलयुताः पर्जन्यमित्रादयः सस्त्रीगाः सुरमङ्गलाः प्रतिदिनं कुर्यात् सदा मङ्गलम् सावधानम् पूजितं कुवलयं कौमादके कुङ्कुमं कौमारीकलहंसपूजितरवं कैलाससैवाध्वनं केयूरं कमलापतिं कलदयं कुर्वन्तु मान्मङ्गलम् श्रीलक्ष्मीनारायण चिन्तन सावधाना खज्जूरं खरखण्डनं खशोर्दाः सुप्रसन्ना मांगल्यगौर्यै नमः हरिद्राज कुङ्कुमचूर्ण विलेपनं समर्पयामि भवस्य देवस्य पत्न्यै नमः तस्य देवस्य पत्न्यै नमः ईशानस्य देवस्य पत्न्यै नमः पशुपतेर्देवस्य पत्न्यै नमः रुद्रस्य देवस्य पत्न्यै नमः नमोस्तुते मांगल्यगौर्यै नमः नीराजनं परिषदा स्कन्धस्थितां भेषणाम् श्रियो मे कामः समृद्धियता फलसिद्धिरस्तु यज्ञो मे ब्रह्मग्रन्थि ఒక రెండు వస్త్రాలు తీసుకుని ఆల్రెడీ వేసి పరివేస్తే శాంతం పద్మాసనస్థం శశిధరమగుణం మంజరత్రం వినేత్రం శూలం వజ్రంజఖడ్గం పరశోభజగం లక్ష్మణం సమర్పయామి త్రివర్ణం సమర్పయామి యోగాం పుష్పం వేద పుష్పవాన్ ప్రజావ
चंद्रनाभां पुष्पं पुष्पवान् प्रजावान् पुष्पान् ఈ యొక్క కన్నకాంతులు అమ్మవారికి అయ్యవారికి సమర్పించుకో. ఓం నమః శివాయ, ఓం నమః శివాయ, ఓం నమః శివాయ, ఓం నమః శివాయ. ఓం